जाताय वै नमो नमः भवे भवेनादि भवे भुवस्तु मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः फलविकिरणाय नमो फलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वे दधिग्रावन्नो इति दधिग्रावन्नो कार्षं जिष्णोरस्वस्य वाजिनः सुरभिनोक्ताकरत्रणहायो पूजितारिषदु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यपपुत्रोदरिषभे नमः नमस्ते स्तुतन्वने बाहुभ्यामुदते नमः शुक्रमसीद्याज्यम् शुक्रमसि ज्योतिरसि तेजोसि देवावस्तवितोत्मना तश्चित्रेण पवित्रेण वसो सूर्यश्च रश्मिभिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवपुतोदरिषभे नमः नमस्ते स्तुतन्वने नमस्ते स्तुतन्वने बाहुभ्यामुदते नमः यादेषु शिवतमा शिवं भगवते नमः शिवासंज्ञाया नमदया नो रुद्रमुनया याते रुद्रशिवा तनोर्घोरापापकाशिनी तया नस्तन्वाशन्तमया गिरिबिन्दाभिजाकसीः यामिषं गिरिशन्तहस्ते दुवर्षस्तवे शिवाङ्गिर्कृतां कुर्मायुं चे पुरुषं जगतो शिवेन मनसा गिरिशाश्चावदामसि यदा सर्वमिज्जगदयक्ष्मगुं सुमना असतो अद्यमो गतति वक्ता प्रणमो दैव्योऽभिषेको अहेमुस्य सर्वान् वयं सर्वास्त्ययाज्ञः असव्यस्ताम्रो अरुणं प्रभुस्तु मङ्गलः हे क्षमाकं रुद्रो वितो दिक्तो दिनादहस्रा को वैशाखं खेडयीमहे असव्योपसर्पदनीलग्रीवो विलोहितः उदैनं भूपा पुरुषं तद्दृष्टतहार्यः उदैनं विश्वाभूतानि सद्दृष्टो मुदयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेषे अधो ये सत्त्वामोहं देव्यो करं नमः प्रमुञ्जधर्मनस्मोमयोराज्ञोद्यां याश्च ते अस्तविषवपराधा भगवो वाम् अवदत्यजनो विष्णुसहस्राक्ष शते शते निषेध्यजानामुखासुमनामः नित्यं नरकवर्धिनो विशल्यो भानवाकुमुदा अनेसन्तस्तेषव आपुरस्तनिषङ्गतिः याते करुणे कृष्णमहस्ते बभूवदेतनः दयास्मान् स्मृतस्मयज्ञया मणिपूजा नमस्ते स्वायुधाय नारदाय विष्णवे उमाभ्यां वदने नमो बाहुभ्यां तमदन्वने परिते जन्मनो हेतिरस्मान् सुरक्तविश्वतः अधो येषु निस्तवारे विष्णुन्निर्माणस्य सम्पूर्ण इष्टकाम्यार्थफलसिद्धिरस्ते भवन्तो महन्तोर्वन्नन्तु तदास्तु అందరూ నమస్కారం చేసుకుని చెప్పండి వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వ కార్యేషు సర్వదా మమ సమస్త కార్య ఆటంక దోష నివారణ సిద్ధి రస్తు మమ సమస్త